हनुमान जनासोनुः वायुपुत्रो महाबलः। रामेष्टः फल्गुणसखः पिङ्गाक्षो अमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले पठेन्नित्यं यात्राकाले विशेषतः। तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।